Subramanya Sukta makes us to dwell in Adhyatmika Ananda, the six-folded spiritual glory in Pranavaswarupa reveals Brahma Sakshatkara. Agnirhotano adhvare vaji sanpariniyate Devo deveshu yajnijaha Paritrivishyaddvarayyatyagni rathiriva Adeveshu prajodadhate Parivajapatih kaviragnirbhavyanyakramit Dadhadratnani dasushe Ajayasrinjaye purodaiva pade savidhyate Divang amitradambhana Asya gha virajivato gnirishitamartyaha Tigmajam bhasya milhudaha Tamarvantannata nadimarudannadivasyushum Marmrityante dive dive Bodhadyanmaharibhyam kubarassaha devyam Acchanahuta utaram Utatyaya jatahari kumara saha devyat Prajata sadya adade Yeshavam devavasvina kumara saha devyah Dirghayurastu somakaha Tayyuvande vavashvina kumaram saha devyam Dirghayuram krunotana Kumaram mata yuvatis samukdham Guha vibhartina dadati pitre Arikamasya naminajjanasa purapashyanti nihitamarhatau Kametam tvañjuvate kumaram Peshi bibharshi mahishi jajana Purvirhi garbhasharado Bhavardha pashyan jatam yadasuta mata Hiranyadantam suchivarnamara Kshetradapasya mayudha mimanam Dadano asma Amritam vibrakvakim mama nindrah krinavan nanukthah Kshetradapashyam sanutascharantam Sumadhyuthanna purushobhamanam Nata agrabhnanna janitahida Paligni rityu patayo bhavanti Keme maryakam vijavanta gobhir najesham gopa aranaschitasa Yayin jagribhurabhate srijantwajadi pashva upanashchikittvani Basam rajanam pasatinjanana Maratayo nidatur martyeshu
ब्रह्माण्यत्रेरपतं सृजन्तु निन्दितारो निन्द्यासो भवन्तु सुनश्चिच्छेपन्निदीतं सहस्राद्यूपादमुञ्चो असमिष्टगिरः एवास्मदग्ने विमुग्धिपाशान् होतश्चिकित्व इहतु निषद्य ऋणीयमानो अपहिमदय्ये प्रमे देवानां प्रतपा उवाच इन्द्रो विद्वान् अनुहित्वा चक्षते नाहमग्ने अनुसृष्ट आगाम् विज्योतिषा बृहता भात्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्माया सगते दुरे वाशिषीते शृङ्गे रक्षसे विनिक्षे उत स्वानासो दिविषन्त्वग्रे स्तिग्मायूथा रक्षसे हन्तवाहु मदेचिदस्य प्ररुजन्ति भामा न वरन्ते परिबाधो अदेवी एतन्ते स्तोमं तु विजात विप्रो रथन्नधीरस्वपा अदक्षम् यदिदग्ने प्रतित्वं देवहर्या सर्वतीरवयेनाजयेम तु विग्रीवो वृषभो वा वृधानो शत्रुवा हर्यः समजातिवेदा इतीवमग्निममृता अवोचन् बर्हिष्मते मनवे शर्मयं सद्भविष्मते मनवे शर्मयं सत् ये यज्ञेन दक्षिणया समक्ता इन्द्रस्य सख्यममृतत्वमानसा तेभ्यो भद्रमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवं सुमेधसः यभुदाजन् पितरो गोमजं वस्मृतेनाभिन्दन् परिवत्सरे फलम् दीर्घायुत्वमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवं सुमेधसः यधतेन सूर्यमारोहयन् दिव्यप्रधयन् पृथिवीयं मातरं वि सुप्रजास्त्वमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवं सुमेधसः अयन्नाभावदति फल्गुवो गृहे देवपुत्रारिणजत्तच्छृणोतन सुब्रह्मण्यमङ्गिरसो वो अस्तु प्रतिगृह्णीतमानवं सुमेधसः विरूपासैदृशजस्तैद्गम्भीरवेपतः ते अङ्गिरसः सूनवस्ते अग्ने परिजज्ञिरे ये अग्ने परिजज्ञिरे विरूपासो दिवस्परि नवग्गो नुदशग्गो अङ्गिरस्तमः स च देवेषु मंहते
इन्द्रेण युजानि सृजन्त भागतो व्रजं गोमन्तमश्विनम् सहस्रं मे ददतो अष्टकर्ण्या अस्रवो देवेष्वग्रत प्रनूनं जायतामजं मनुस्तोग्मे वरोहतु यः सहस्रं शताश्वं सद्यो दानायमं हते न तमश्नोति कश्चन दिवयीवसान् वारभम् सवर्णस्य दक्षिणापि सिन्धूरिव पप्रथे उत दासा परिविशे स्वद्दिष्टि गोपरीणसा यदुस्कुर्वश्च मामहे सहस्रदाग्रामणीर्मारीषन्मनुः सूर्येणास्यजतमानैतु दक्षिणा सावर्णेर्देवा प्रतीरन्त्वाजुर्यस्मिन्नश्रान्ता असनामवाजम्